सहस्रश्लोभैषागुं येडयेमहे असव्यावसृत्पदिनीलग्रीवो विलोहितः उदैनं गोपा अदृशन्नदृशन्नरहार्यः उदैनं विस्माभूतानि सदृष्टोपयातनः लोकरं नमः प्रमुञ्च धर्मनस्तो भयोरात्नियोद्याम् यस्य ते हस्ते शवपराता भगवावपाम् अवतत्य धनस्त्वं सहस्राक्ष सतेषु ते निसेव्य संज्ञानां मुखासिवानः सुमना भवा विद्यन्तमः कपर्दिनो विसर्यमानभागं वस्तेति जगतां पतये नमो नमः रुद्राय तथाविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमः नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमः मंत्रिणे वाणिजाय रक्षाणां पतये नमो नमो भवन्तये वारवस्फुटाय औषधीनां पतये नमो नमः भूत्येर्घोषाय क्रमयते भक्तीनां पतये नमो नमः पुत्रभीताय धावते सत्त्वनां पतये नमः नमस्तमानाय व्याधिनीनां पतये नमो नमः ककुवाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिन विशुद्धमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायोनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः स्त्रुकाविद्या जिघागुं सद्योमुष्णुतां पतये नमो नमः सिमध्यो नक्तं चरज्जवृतानां पतये नमो नमः विष्णेशिने गिरिचराय कुलुञ्चानां पतये नमो नमः ईशमध्यो धन्वादिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिधानेभ्यश्च वो नमो नमः आयत्यभ्यो विसृजेभ्यश्च वो नमो नमः स्यभ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः सवभ्यो जाग्रभ्यश्च वो नमो नमः तिष्ठभ्यो दावभ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च सिद्धिगन्ताय च नमः खवर्धिने च युक्तकेशाय च नमः सहस्राक्षाय च हृतधन्वने च नमः गिरिसाय च दिव्यविष्टाय च नमः वीरुष्टमाय चेशमते च नमः रस्वाय च वामनाय च नमः बृहते च वर्षीयसे च नमः बुद्धाय च समृद्ध्वने च नमः अग्नियाय च प्रथमाय च नमः आसवे च जलाय च नमः शीघ्रियाय च शीघ्राय च नमः भूम्याय च वस्वन्याय च नमः श्रोत्रस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च अपरजाय च नमः मध्यमाय च अपगल्भाय च नमो जगन्याय च बुद्धियाय च नमः स्वाभ्याय च प्रतिशल्याय च नमो जाम्याय च क्षेम्याय च नमो भूर्भर्याय च कल्याय च नमः स्मोत्याय च अवसाम्याय च नमो भन्याय च गक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुचेनाय च सुरधाय च नमः सोनाय च अपविन्दते च नमो बर्मिने च वरोधिने च नमः बिल्मिने च कवचने च नमः स्मृताय च स्मृतसेनाय च नमो दुन्दुभ्याय च हव्याय च नमो दुष्टवे च प्रभुताय च नमो धूताय च रहिताय च नमो निषङ्गिने च षड्मते च नमः स्थीक्ष्णे सवे च युधने च नमः स्वायुधाय च स्वधन्वने च नमः श्रुत्याय च वत्याय च नमः घाट्याय च नीट्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैसन्ताय च नमः कोप्याय च भट्याय च नमो वर्जाय च नमो मेघ्याय च विद्युत्याय च नमः गीतयाय च दत्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तोपाय च लेफ्ट हैंड కింద వేసారు రైట్ హ్యాండ్ తో అరిచేత్తో ప్రాక్టీస్ చేసి ఇలా కంటిన్యూ చేసుకుని ఫింగర్స్ నుంచి నీళ్ళు కరెక్ట్గా రిలీజ్ చేయండి. ఓం హర నమః పార్వతీపతయే హర హర మహాదేవ శంభో శంకర
ఓం నమః సోమాయ చ రుద్రాయ చ నమః సాంబ్రాయ చ అరుణాయ చ నమః సంఘాయ చ పశుపతయే చ నమః రుద్రాయ చ భీమాయ చ నమో అగ్నిదేవతాయ చ గురుదేవతాయ చ నమో హస్తే చ హరియతే చ నమః రుద్రేభ్యో హరికేశేభ్యో నమస్కారాయ నమస్కంభవే తమయో భవేత नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेत्याय च गुह्याय च नमः भार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः नाथर्याय च लाभ्याय च नमः शिव्याय च वेण्याय च नमः सिगत्याय च वाक्याय च नमः हिरण्याय च प्रपत्याय च नमः शिलाय च क्षयनाय च नमः कपद्धिने च पुलस्तये च नमो गोष्ठ्याय च गुह्याय च नमस्तव्याय च गेह्याय च नमः कात्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शिव्याय च वेण्याय च नमः सिगत्याय च प्रवाह्याय च नमः हिरण्याय च प्रलत्याय च नमः शिलाय च क्षयनाय च नमः कपद्धिने च पुलस्तये च नमो गोष्ठ्याय च गुह्याय च नमस्तल्प्याय च गेह्याय च नमः कात्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शिव्याय च हरित्याय च नमो लोक्याय च लप्याय च नमः भूर्याय च सूर्याय च नमः पल्याय च वर्णसिद्ध्याय च नमो भगुरमानाय च अभिघ्नते च